नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य विंशतिकथायाः विषये आलोचनां करिष्यामः। एतस्याः विंशतिकथायाः शीर्षकस्य नाम भवति पापस्य फलम्। अतः आयान्तु तद्विषये आलोचयामः। एकस्मिन् ग्रामे ललन गुलन नाम्नोः द्वौ बन्धू आस्ताम्। तौ द्वौ कृषकौ अभूताम्। द्वौ क्षेत्रं कर्षयित्वा एकस्याः पुष्करिण्याः समीपम् अगच्छताम्। पुष्करिण्याः निकटे उपविश्य सुखदुःखयोः विषये सम्भाषणम् अकुरुताम्। सम्भाषणात् परं विचिन्तितवन्तौ यत् एतावन्तं परिश्रमं कृत्वापि दिवसे वारद्वयं भोक्तुं रोटिका न प्राप्यते। अतः आवां ग्रामं त्यक्त्वा नगरं गमिष्यामः। ग्रामतः नगरं 20 किलोमीटर दूरे आसीत्। द्वौ प्रातः उत्थाय नित्यकर्म समापितवन्तौ किञ्चित् धनं नीत्वा नगराभिमुखं यात्राम् अकुरुताम्। मार्गे गमनावसरे 12 अधिकः उष्णः आसीत् इति हेतोः द्वौ एकस्यां वृक्षछायायां विश्रामं नेतुं निर्णयं कृतवन्तौ। अर्धघण्टायाः परं दृष्टवन्तौ यत् तस्य वृक्षस्य मूले सुवर्णं पतितमस्ति। पतितं सुवर्णं दृष्ट्वा आश्चर्यमन्वभूताम्। तौ द्वौ स्वमनसि विचिन्तितवन्तौ यदि आवां सुवर्णं प्राप्स्यावः तर्हि कोटिशौ भविष्यावः। द्वयोः मनः पापे निमग्नमभूत्। अत्रान्तरे गुलनः ललनं प्रति अवोचत्, भोः ललनभ्रातः, बुभुक्षा मां वाधते। अतः भोजनस्यायोजनं कारय इति। ततः नगरम् अल्पे दूरे आसीत्। ललनः उवाच, मित्र कामपि चिन्तां मा कुरु। अहं नगरं गत्वा तुभ्यं रोटिकां चायं च आनेष्यामि। त्वमत्र विश्रामय। एतद्दुक्त्वा ललनः नगराभिमुखं प्रतस्थे। गमनमार्गे तस्य मनसि एका पापभावना आगता।
गुलनं मारयित्वा सम्पूर्णमेव सुवर्णम् अहं नेष्यामि इति अस्याः कुभावनायाः विषये विचिन्त्य ललनः गुलनं मारयितुं योजनाम् अकरोत्। अनया कुभावनया चायापणं प्रति अगच्छत्। रोटिकां भुक्त्वा चायं च अपीवत्। तदनु रोटिकां चायं च गुलनाय आनयामास। आगमनमार्गे चाये विषमिश्रणम् अकरोत्। ललनः चिन्तितवान् गुलनः चायं पीत्वा निद्रास्यति, तदनु मम कार्यं सफलं भविता। तथैव गुलनस्य मनसि पापभावना अपि आगता। सोऽपि ललनं मारयित्वा सुवर्णं सर्वं नेष्यामीति व्यचिन्तयत्। अत्रान्तरे ललनः रोटिकां चायं च आनीय गुलनं प्रति आगच्छत्। गुलनस्य सम्मुखे संस्थाप्य उक्तवान् स्वबुभुक्षां पिपासां च निवारय। गुलनः अकथयत् आदौ हस्तपादौ प्रक्षालयामि, तदनन्तरं खादिष्यामि। त्वं निकटस्थकूपात् किञ्चित् जलमानीय मह्यं दातुं शक्नोषि वा? कूपात् जलं निष्कासयितुं मम अभ्यासः नास्ति। तदनु ललनः अवोचत् निश्चयेनैव अहमिदानीं कूपजलम् आक्रष्टुम् आनेष्यामि इति। ततः उक्त्वा ललनः कूपस्य समीपम् अगच्छत्। जलाकर्षणावसरे गुलनः ललनं कूपे निक्षिप्तवान्। ललनः त्रायस्व त्रायस्व इति आर्तध्वनिम् अकरोत्, परन्तु तत्र ललनस्य शब्दं श्रोतुं कोऽपि नैव आसीत्। कूपे म्रिये म्रिये इति उच्चैः क्रन्दनं कृत्वा शनैः शनैः कूपजले ललनः सलिलसमाधिमाप्तवान्। अत्र गुलनः आनन्देन नृत्यमकरोत्। इदानीं मम शत्रुः मृतवान्, अतः अधुना सुवर्णविभाजनस्यावश्यकता एव नास्ति। सर्वमेव सुवर्णं मम अभवत् इति। एतद् विचिन्त्य वृक्षतलमागत्य आदौ सुखेन रोटिकां भुक्त्वा चायं च पास्यामि इति व्यचिन्तयत्। ततः परं सर्वमेव द्रव्यं नीत्वा स्वग्रामं गमिष्यामि इति। अतीव वेगेन सः चायम् अपीवत्, किन्तु सः न अजानत् यत्
चाये विषम मिश्रितम् आसीत् इति अतः चायपानात् परं गुलनः धराशायी अभवत्। इत्थमेव द्वौ कालस्य कवले कवलितौ अभूताम् तथा पापस्य फलं भुक्तवन्तौ। सुवर्णं यत्रासीत् तत्रैव अपतत् किन्तु पापकारणात् तौ द्वौ ललनगुलनौ मृतवन्तौ। अस्मादुच्यते पापं पापमिति सर्वे च वदन्ति न ते च जानन्ति पापं कुकर्मणः फलं तत्क्षणे प्राप्यते विचिन्त्य दूरे तिष्ठन्ति। शिक्षा अस्मात् कदापि मित्रद्रोहः नैव कर्तव्यः। अद्य एतावत् पर्यन्तं विंशतिकथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः एकविंशतिकथायाः विषये आलोचनां करिष्यामः। सर्वेभ्यः धन्यवादाः। नमो नमः।